ॐ श्री श्रीसीतारामचन्द्रप्रभुकी जय जै श्रीराम् ॐ अस्य श्री, श्री स्तोत्रमहामन्त्रस्य हनुमद्बडबानलस्तोत्रमहामन्त्रस्य श्रीरामचन्द्रऋषिः श्रीबडबानल हनुमान् देवता मम समस्तरोगप्रशमनार्थम् आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं हनुमत् बडवान्ल स्तोत्रजपमहं करिष्ये ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रमसकलदिग्मण्डल पिशोवितानधवलीकृतजगत्रितय वज्रदेह रुद्रावतार लङ्कापुरीदहन उमा अनलमन्त्र उदधिबन्धन दशशिरः कृतान्तक सीताश्वासन वायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसाहाय्यकरण पर्वतोत्पाटन कुमार कुमारब्रह्मचारीन् गम्भीरनाथ सर्वपापग्रहवारन सर्वज्वरोच्चाटन दाकिनी विध्वंसन ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय सर्वग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर त्र्याहिकज्वर त्र्याहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वरान् चिन्दि चिन्दि यक्षराक्षस भूतप्रेत यक्षराक्षसभूतप्रेतपिशाचान् उच्चाटय उच्चाटय ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते ॐ ह्रां ह्रीं ह्रूं ह्रैं ्रौं ह्रः आं हां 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 औं सौं एहि एहि ॐ हं ॐ हं ॐ हं ॐ नमो भगवते श्रीमहाहनुमते चक्षुर्भूतानां चागिनी दागिनी विषमदुष्टा विषम हर हर आकाशभुवनमेदय भेदय छेदय छेदज मारय मारज शोषय शोषय मोहय मोहय ज्वालय ज्वालज प्रहारय प्रहारय सकल माया भेदय भेदय ओम ह्रा ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकलबन्धन मोक्षणं कुरु कुरु, कुरु शिरशूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नाग पाश अनन्त वासुकी रक्षक कर्कोटक कालियान् यक्षकुल जलगत बिलगत रात्रिञ्जर दिवाचर सर्वान्निर्विषं कुरु कुरु स्वाहा राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र छेदय छे स्वमन्त्र स्वयन्त्र स्वविद्याः प्रकटय प्रकटय सर्वारिष्टान् नाशय नाशय सर्वशत्रून् नाशय नाशय असाध्यम् साधय साधय पुम्पट् स्वाहा <laughs> इति श्रीविभीषणकृत हनुमत् बडबानलस्तोत्रम् ప్రతినిత్యము మూడు పూటల ఈ స్తోత్రాన్ని ఎవరైతే చదువుతారో లేదా వింటారో వారికి ఎటువంటి రోగాలు కలగవు సమస్త రోగాలు తొలగిపోతాయి అంతేకాకుండా ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది విష జ్వరాల సైతం తగ్గిపోతాయి అపమృత్యు భయం తొలగిపోతుంది గండాలు తప్పిపోతాయి శత్రువుల వల్ల కలిగే భయం ఉండదు శత్రువుల బాధ ఉండదు సర్వకార్యాలలో సిద్ధి కలుగుతుంది సత్సంకల్పాలు నెరవేరుతాయి రాజభయము చోర ఉండదు అపాయాలు కలుగుతాయి ఈ స్తోత్ర పఠనం ఎక్కడైతే జరుగుతుందో అక్కడ స్వామి వచ్చి వింటుంటారు అక్కడ భూత ప్రేత పిశాచాలు ఉండవు పారిపోతాయి నరఘోష నిర్మూలమవుతుంది ఆర్థిక ఇబ్బందులు తొలగుతాయి విద్యార్థులకి ఏకాగ్రత పెరుగుతుంది చదువులో ఉత్తీర్ణతను పొందుతారు శ్రీ సీతారామచంద్ర ప్రభువుల సంపూర్ణ అనుగ్రహం కలుగుతుంది హనుమంతుల వారి కృపా కటాక్ష వీక్షణలు మనపై ఉంటాయి లోకాసమస్త సుఖినో భవంతు 제이스티라, 제제이스티라.